गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नमस्कारः। अत्र मह्यं प्रदत्तः विषयः न्यायभाष्ये पदशक्तिविचारः। अत्र पदं नाम किम् इति सूत्रोक्तं लक्षणम् उक्त्वा अग्रे गमिष्यामि। ते विभक्त्यन्ताः पदम् इति सूत्रं। ते नाम इतः पूर्वं वर्णाः निरूपिताः। वर्णाः यदि विभक्त्यन्ताः तर्हि तादृशवर्णसमुदायः पदम् इति अर्थः। विभक्तिश्च द्विविधा, नामिकी आख्यातिकी इति उच्यते। नामिकी नाम नामिकी विभक्तिः, तस्याः उदाहरणं तावत् ब्राह्मणः इति नाम सुविभक्तिः इत्यर्थः। आख्यातिकी नाम तिङ्विभक्तिः, पचति इत्यादिकं पदम् इति सूत्रे उक्तम्। ततः परं पदानां कुत्र शक्तिः इति विचारः। तत्र सूत्रमस्ति, तदर्थे व्यक्ति आकृति जाति सन्निधौ उपचारात् संशयः। संशये किं बीजं? पदशक्तिः कुत्र अस्ति इत्यत्र व्यक्तौ उच्यताम् अथवा जातौ उच्यताम् अथवा आकृतौ उच्यताम्। किमर्थं सन्देहः इति चेत् त्रिषु अपि अत्र पदानाम् उपचारः दृश्यते इति कृत्वा अविनाभावेन त्रयाणामपि उपस्थितिर्जायते। गौः इति पदं यदि अस्माभिः प्रयुज्यते तर्हि झटित्येव गोत्वस्य उपस्थितिः, गोव्यक्तेः उपस्थितिः, गोः आकृति उपस्थितिरपि जायते इति कृत्वा अस्माकं सन्देहः जायते गोपदस्य कुत्र शक्तिः इति। तत्र प्रथमं सूत्रमस्ति, तदर्थे जात्याकृति जातिसन्निधौ उपचारात् संशयः इति। समाधानमुक्तं, व्यक्तौ एव पदानां शक्तिः। किमर्थम् इति चेत् तत्र सूत्रं, या शब्द समूह त्याग परिग्रह संख्या वृद्धि अपचय वर्ण समास अनुबंधानां व्यक्तौ उपचारात् व्यक्तिः इति सूत्रं। पुनरेकवारम् उच्यते, या शब्द समूह त्याग परिग्रह संख्या वृद्धि अपचय वर्ण समास अनुबंधानां व्यक्तौ उपचारात् व्यक्तिः इति सूत्रं। नाम पदशक्यः अर्थः व्यक्तिरेव। एकैकमपि उदाहरणं, या शब्दः, या गौः तिष्ठति, या गौः निषण्णा इति या शब्दसमभिव्याहारात् व्यक्तिः एव तत्र पदेन उपस्थाप्यते इति कृत्वा व्यक्तिशक्तिवादः अत्र व्यवस्थापितः। एवमेव समूहः, गवां समूहः इति लोके प्रयोगः। यदि गोपदस्य गोत्वम् अर्थः उच्यते तर्हि समूहः इति पदं समभिव्याहृततया प्रयोक्तुं न शक्यते। तर्हि गवां समूहः इति प्रयोगस्वारस्यात् गोपदस्य व्यक्तिरेव अर्थः। तृतीयमस्ति त्यागः, गां ददाति, ब्राह्मणाय गां ददाति इत्यत्र त्यागपदार्थः धातुना लक्ष्यते उच्यते। तत्र तावत् व्यक्तेः एव दानं भवति, न तु जातेः इति कृत्वा तत्र त्यागार्थक धातुसमभिव्याहारस्थले व्यक्तिबोधकत्वमेव स्वीक्रियते पदस्य। अनन्तरं गवां समूहः, धर्मं विना अस्माभिः समूहः वक्तुं न शक्यते, केवलं व्यक्तौ शक्तिः स्वीक्रियते। समूहः नाम अनेकत्वे सति अशेषत्वमिति वक्तव्यं।
समूहः नाम अनेकत्वे सति अशेषपदार्थवाचकः समूहशब्दः। अनेकः इति तेषां जातेः तावत् एकत्वात् व्यक्तेः एव अनेकत्वं वक्तुं शक्यते इति कृत्वा परन्तु तत्र अनुगतधर्मं विना अस्माभिः वक्तुमेव न शक्यते किल। अनुगत उच्यते तत्रैव प्रश्नः। वदामि जातिविशिष्टव्यक्तिवादे तु क्लेशो न भवति, अतः केवलव्यक्तिवादे तु अयं क्लेशः भवति किल। सर्वं पूर्वपक्षः। सिद्धान्ते तावत् जातिविशिष्टव्यक्तावेव शक्तिः इति सिद्धान्तः। अतः सर्वं व्यक्तिमात्रबोधकत्वं पदानाम् इति अभिप्रायेण पूर्वपक्षः प्रचलति। सिद्धान्तः इति कथं। अनन्तरं परिग्रहः। परिग्रहः नाम स्वत्वेन अभिसम्बन्धः परिग्रहः। कौण्डिन्यस्य गौः ब्राह्मणस्य गौः इत्यत्र स्वत्वं यदस्ति स्वव्यक्तिभेदेन भिन्नं भिन्नं भवति। तर्हि स्वत्वम् उपपादनीयं चेत् व्यक्तिनानात्वम् अपेक्षते। तर्हि यदा व्यक्तिबोधकत्वं पदानां तदा एव एतादृशप्रयोगः स्वरसतः सम्भवति इति कृत्वा व्यक्तिबोधकत्वं स्वीकर्तव्यम् इति परिग्रहः इत्यनेन उक्तं। संख्या 10 गावः 20 गावः इति यदा उच्यते तर्हि व्यक्तीनामेव नानात्वे एतत् उपपन्नं भवति। एतादृशप्रयोगः उपपन्नः भवति। समूहः संख्याविशेषः न ज्ञायते। अत्र संख्याविशेषः ज्ञायते तावत्। तर्हि 20 गावः 10 गावः इत्यत्र व्यक्तिनानात्वे एव एतादृशप्रयोगः भवति। तर्हि व्यक्तिबोधतात्पर्यमस्ति अत्र इति कृत्वा पदानां संशयः कुत्र भवद्भिरुक्तं समीचीनमस्ति कः भेदः इति, परन्तु अपरो अन्योपि संशयः एभिः वाक्यं गवां समूहः इति वाक्यं स्वीकृतं। गवां समूहपदं श्रूयते एव। इदानीं तत्र उक्तं किल संख्याविशेषः यत्र श्रूयते तत्र तदस्ति। अन्योपि संशयः एभिः समूहपदमपि तत्र योजितं। तत्र कथं समूहपदं योज्यते चेत् समूहः अर्थः भासते एव। इदानीं पदाभावे किल इदानीम् अस्माभिः आलोचनीयं। भवद्भिः गवां समूहः इति वाक्यं उक्तमिति मया श्रुतं, तथा अस्ति वा? तर्हि इदानीं तत्र किं विशेषेण भासते, विशिष्टतया किं भासते? गवां समूहः इत्यत्र समूहः भासते इति वक्तव्यं वा? पदेनैव भासते किल, पदवाच्यमेव। केवलं गोव्यक्तयः नाना सन्ति इत्येव भासते, समीचीनं भो। संख्या न भासते। इदानीं समूहः अर्थः विशिष्टतया क्रमेण अत्र समूहः इति भवद्भिरुक्तं। समूहः पदमेव अस्ति किल, पदमेव अस्ति, वाच्यतया तद् भासते एव। तेषां प्रश्नः अवगतः, समाधानमपि भवद्भिरुक्तं, ज्ञातं, तत्सर्वं जातं भोः, सर्वं जातं। मम शङ्का एवं जाता, आदावेव जाता, मध्ये किमर्थमिति नया भवद्भिः पृष्टमिति उक्त्वा मया योजितम्। इदानीं उदाहरणं गवां समूहः इति वाक्यं स्वीकृतं। समूहः भासते एव, विशिष्टतया किं भासते? ओहो, समूह घटः इत्युक्तौ घटत्वेनैव घटः भासते, समूहः इत्युक्तौ समूहत्वेनैव समूहः भासते। तादृशभेद भोः तादृशभेदप्रतिपादनात् भोः अयम् उपक्रमः समूहत्वेन समूहः केवलसमूहः इति भेदप्रतिपादनार्थम् अयम् उपक्रमः नास्ति। अत्र समूहः कश्चन विशिष्टः अंशः भासते इति किल एभिः उपक्रान्तं। तद् समूहपद घटितमेव स्वीक्रियते चेत् समूहः भासते एव। अभासने दोषः, भानमस्ति, अभासने दोषः, भासने वैशिष्ट्यं किमस्ति? अतः उदाहरणं तद् भवितुम् अर्हति वा इति शङ्का जाता।
एकवारम् आलोचयन्तु। वृद्धिः अवर्धत गौः इति प्रयोगः। वृद्धिः तावत् व्यक्तेरेव भवति इति कृत्वा जातेः तावत् वृद्धिः न भवति इति कृत्वा अत्र व्यक्तिबोधकत्वमेव पदानाम्। अनन्तरम् अपचयः, इत्थमेव अपचयः, वृद्धि अपचय वर्णः कृष्णा गौः शुक्ला गौः इति जातेः तावत् वर्णः नोपवर्णः इति कृत्वा व्यक्तिबोधकत्वमेव। अनन्तरं वर्णसमासः, समासः नाम गोः हितं गोहितं, गोः सुखं गोसुखम् इति पदान्तरेण समासः व्यक्तिबोधकत्वे एव सम्भवति, जातिबोधकत्वे तावत् नैव सम्भवति। अनन्तरम् अनुबन्धः, अनुबन्धः नाम स्वरूपजननसन्तानः अनुबन्धः, गौः गां जनयति इति प्रयोगः अस्ति। यदि गोपदस्य गोत्वजातिः अर्थः गोत्वजातेः जननं तावत् नैव भवति इति कृत्वा अनुबन्धोऽपि नोपपद्यते, तर्हि एतादृश दशहेतुभिः व्यक्तिबोधकत्वमेव पदानाम्। प्रायः ये हेतवः उक्ताः ते सर्वे गुणत्वेन घटिते। संख्या परिग्रह इत्यादि रूपं वर्णाः प्रायः ते सर्वे गुणत्वेन परिगृहीतुं शक्यते। केचन गुणवत्वेन तेषां विधि हेतुम् अङ्गीक्रियते चेत् गुणवत्वं च जातेः आप्लिकेशन् सूत्रं तावत् मुनिना प्रयुक्तम्। अवगतं वा? तर्हि नियोगपर्यनियोग अनर्हत्वात् स्वतन्त्र इत्यस्य मुनेः इति कृत्वा तैः यदुक्तं तदेव व्याख्या क्रियते। अनन्तरं व्यक्तिबोधकत्वमेव पदानाम् इति उच्यते चेत् न तदनवस्थानात् इति सूत्रम्। केवलं व्यक्तिमात्रं बोधयितुं पदं न समर्थं, परन्तु जातिविशिष्टां व्यक्तिमेव बोधयति पदम् इति कृत्वा केवलव्यक्तिमात्र बोधकत्वं पदानां नास्ति इति अनेन सूत्रेण निराकृतं। तदुपरि प्रश्नः, यदि व्यक्तिबोधकत्वं पदानां न स्यात् तर्हि कथं या शब्दसमूह इत्यादि स्थले मया व्यक्तिबोधपरत्वं प्रतिपादितं खलु, तस्य का गतिः इति चेत् तत्र उच्यते लक्षणयापि उपपादयितुं शक्यते। व्यक्तिः लक्षणयापि उपपादयितुं शक्यते इति इदानीम् अग्रिमं सूत्रं। इदानीं शक्तिः कुत्र इति नोच्यते। व्यक्तिमात्रे शक्तिर्नास्ति इति तावदेव इदं व्यक्तिमात्रे शक्तिर्नास्ति, आकृतिमात्रे शक्तिर्नास्ति, जातिमात्रे शक्तिर्नास्ति, अनन्तरं व्यक्ति आकृति जातयुक्त पदार्थः इति इदानीं नैव उच्यते। अग्रिमं सूत्रमस्ति, व्यक्तिबोधनार्थं शक्तिः वक्तव्या इति नास्ति, व्यक्तिमात्रे शक्तिः वक्तव्या इति नास्ति। सहचरण स्थान तादर्थ्य वृत्त मान धारण सामीप्य योग साधन आधिपत्येभ्यः ब्राह्मण मंच कट राज सक्तु चंदन गंगा शाकट अन्न पुरुषेभ्यः अतद्भावेपि उपचारः इति सूत्रं। क्रमेण एकैकं पश्यामः। इदानीं यष्टिकां भोजय इति प्रयोगः अस्ति। यद्यपि यष्टिका शब्दः जातिवाचकः, तथापि तत्र सहचरणवशात् ब्राह्मणे लक्षणं, यष्टिका शब्दस्य ब्राह्मणे लक्षणं, तर्हि सहचरणम् अत्र ब्राह्मणः इति क्रमेण स्वीकर्तव्यम्। द्वितीयमस्ति स्थानं,
मञ्चाः क्रोशन्ति इत्यत्र मञ्चस्थाः पुरुषाः क्रोशन्ति इति यद्यपि मञ्चत्वजातौ शक्तिः वर्तते पदस्य तथापि व्यक्तिबोधः कथम् इत्युक्तौ लक्षणया मञ्चस्थे मञ्चस्थ पुरुषाः क्रोशन्ति इत्यत्र पुरुषवाचकत्वं मञ्चपदस्य नास्ति पुरुषरूपव्यक्तिवाचकत्वं मञ्चपदस्य नास्ति चेदपि लक्षणया अस्माभिः उपपाद्यते अत्र साधिवाचकत्वम् इति किमपि न वक्तव्यम् अत्र मञ्चाः क्रोशन्ति मञ्चस्थपुरुषरूपव्यक्तिवाचकत्वं मञ्चपदस्य नास्ति चेदपि अतद्भावेपि मञ्चस्थपुरुषे उपचारः वर्तते इति द्वितीयं जातम् पञ्चाः क्रोशन्ति इति प्रयोगः एतैः उक्तम् इति कृत्वा मया काचित् कल्पना कृता यदा हास्पिटल् मध्ये अनेके मञ्चाः सन्ति तत्र कैचन व्याधिवशात् किञ्चित् किन्तु केनापि तथा प्रयोगः क्रियते न मया कल्पना कृता यत्र उपपन्नमस्ति तत्र कर्तुं शक्यते कर्तुं शक्यते मया तथा कल्पना कृता अनेके यत्र मञ्चाः भवन्ति लाक्षणिकेषु सर्वेष्वपि ईदृशी एव स्थितिः गङ्गायां घोषः इति केन प्रयोज्यते अनन्तरं तृतीयं कटं करोति इति प्रयोगः वस्तुतः कटार्थं वीरणं करोति सः परन्तु कटार्थं वीरणं वीरणं करोति। वीरणम् इत्युक्ते वीरणं नाम परस्परं तन्तूनां योगकरणं ऊयते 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 समीचीनं तमिळ्भाषायां वीरणम् इत्युच्यते भोः वीरणं वीरणं भोः वीरणं भोः एभिः वीरणम् इत्युच्यते परन्तु ऊयते इति भवद्भिः अन्यः वीरणम् इत्युच्यते भोः। वीरणम् इत्युक्ते वीरणं नाम तन्तवः भवन्ति खलु दन्तविशेषः तस्य समीचीनं भोः भवद्भिरुक्तं ज्ञातं वीरणं वयन वीरणम् इत्युच्यते किल वयनम् इत्युक्तौ पटविषये वयनं कथञ्चित् वक्तुं शक्यते वयनं प्रयोगः वर्तते वीरणं तत्र ऊयते इति प्रयोगः ऊयते इति प्रयोगः अस्ति तत्र क्लेशः एभिः वीरणम् इति पदं प्रयोज्य सः अर्थः प्रतिपाद्यते कथम् अयम् अर्थः लभ्यते तर्हि तृतीयं जातं चतुर्थमस्ति तत्र वृत्तं यमः राजा कुबेरः राजा इत्युक्तौ तद्वद् वर्तते इत्यभिप्रायेण यमवत् अयं भयं जनयति अयं राजा यमो राजा इति एकनिमिषं वि इत्युपसर्गपूर्वकात् एरगतौ इति एरा इट्प्रत्यये वीरणम् इति विशेषेण ईरणं नाम योजनं संयोजनम् इति अर्थः स्यात् वा वीरणम् इति पदं प्रयोज्यते एरधातुः अस्ति तं धातुं स्वीकृत्य कथञ्चित् नागरभाष्ये तादृशप्रयोगः वर्तते तदेव कथं कुर्वन्तो वीरणादि इति वर्तते वीरण समीचीनं तत् कथं योजनीयम् इति चिन्त्यते अनन्तरं माणम् आढकेन मिताः सक्तवः आढकं सक्तुः इति आढकाः सक्तवः इति एवं प्रयोगः वर्तते इत्युक्तौ तावत् परिमाणकसक्तुपदार्थः इत्यभिप्रायेण तत्र प्रयोगः दृश्यते धारणं तुलया धृतं घृतं तुला घृतम् अथवा तुलया धृतं चन्दनं तुलया धृतं चन्दनं तुलाचन्दनम् इति प्रयोगः लाक्षणिकप्रयोगः अनन्तरं सामीप्यं गङ्गायां गावः चरन्ति इत्यत्र सन्निकृष्टः देशः तत्र उपलक्ष्यते अनन्तरं योगः नाम कृष्णेन वर्णेन युक्तः गौः इति कृत्वा कृष्णा गौः इति प्रयोगः अनन्तरं सामीप्य योगसाधनम् अन्नं प्राणाः इति वर्तते आयुर्घृतम् इत्यादि स्थले तावत् आयुस्साधनं घृतं
प्राणसाधनम् अन्नम् इति लाक्षणिकप्रयोगः वर्तते। अनन्तरं सामीप्ययोगसाधन साधन आधिपत्येभ्यः अयं पुरुषः कुलम् अयं पुरुषः गोत्रम् इति अधिपत्यर्थे। इदानीं वैकुण्ठः इति विष्णोः नाम। को अर्थः इत्युक्ते वैकुण्ठलोकस्य अधिपतिः विष्णुः वर्तते इति कृत्वा वैकुण्ठः विष्णुः इति उच्यते। तर्हि अत्र आधिपत्यम् अन्यस्मिन् स्थानेपि स्थातुं शक्यते। आधिपत्यम् आधिपत्यम् इति विवक्षाविशेषः। अतः एतादृशबलात् इत्युक्ते लक्षणयापि व्यक्तिबोधकत्वम् आधिपत्यम् इत्यस्य अयं पुरुषः कुलस्य अधिपतिः वर्तते कृत्वा अयं पुरुष एव कुलम्। इदानीम् अस्माभिः वक्तुं शक्यते मोडी भारतम् इति उच्यते खलु, तद्वदेव। कुटुम्बशास्त्री इति तर्हि लक्षणयापि पदानां व्यक्तिबोधकत्वम् उपपादयितुं शक्यते। व्यक्तौ शक्तिः स्वीकर्तव्या इति नास्त्येव निर्बन्धः। अस्तु, तर्हि आकृतिः पदवाच्या भवतु। आकृतिः तदपेक्षत्वात् सत्त्वव्यवस्थानसिद्धेः इति सूत्रम्। आकृतिः नाम नियत अवयवानां व्यूहः आकृतिः। नियत अवयवानां व्यूहः आकृतिः। तर्हि आकृतिः एव पदवाच्या, गोपदवाच्या। आकृतिग्रहः अस्ति चेदेव अयं गौः इति व्यवहारः भवति। तर्हि आकृतिग्रहाधीनत्वात् आकृत्यपेक्षत्वात् तदपेक्षत्वात् सत्त्वव्यवस्थानसिद्धेः इति सूत्रबलात् आकृतिरेव पदवाच्या इति उक्तम्। तदपि न भवति। न तत्रैव अत्रापि यथा पूर्वमुक्तं केवलम् आकृतिमात्रं पदवाच्यं न भवति, परन्तु जातिविशिष्टव्यक्तिबोधकत्वमेव स्वीकर्तव्यम् इति कृत्वा जातिग्राहः अवश्यम् अपेक्षते। अतः आकृतिमात्रं पदवाच्या न भवति। एतत् खण्डनार्थं सूत्रं किमपि न निर्दिष्टं, भाष्ये एव अस्माभिः अवगन्तव्यम् इति जातम्। अस्तु, जातिः केवला जातिः एव पदवाच्या भवतु इति चेत् तत्र सूत्रमस्ति। व्यक्ति आकृतियुक्तेपि अप्रसङ्गात् प्रोक्षणादीनां मृद्गवके जातिः इति सूत्रम्। अन्वयः एवमस्ति। व्यक्ति आकृतियुक्तेपि मृद्गवके प्रोक्षणादीनाम् अप्रसङ्गात् जातिः पदवाच्या भवति इति अन्वयः उच्यते। गां प्रोक्षय इति यदि वयं वदामः, वस्तुतः यः गौः अस्ति तस्याः उपरि एव प्रोक्षणम् अस्माभिः क्रियते। मृद्गौः यः वर्तते, यद्यपि व्यक्तिः यद्यपि आकृतिसम्पन्ना वर्तते, मृद्गौः आकृतिसम्पन्ना अस्ति, तस्याः उपरि प्रोक्षणं न क्रियते। तर्हि व्यक्ति आकृतियुक्तेपि मृद्गवके प्रोक्षणादीनाम् अप्रसङ्गात् तर्हि कुत्र अस्माभिः प्रोक्षणं क्रियते इत्युक्तौ वस्तुतः गोत्वजातिविशिष्टा या वर्तते तस्याः गोः एव प्रोक्षणं विधीयते इति कृत्वा गोत्वमेव जातिरेव गोपदवाच्या इति वक्तव्यम् इति। जातिः केवला जातिः एव पदवाच्या इति एतत् सूत्रबलात् लभ्यते। एतदपि न भवति। केवलशुद्धा जातिः पदेन बोधयितुं न शक्यते। तर्हि किं भोः कुत्र शक्तिः इति चेत् व्यक्ति आकृतिजातयस्तु पदार्थः इति। लक्षणयापि साधिबोधः वर्तते। व्यक्तिपक्षे उपचारः दृश्यते, जातिपक्षे उपचारः दृश्यते। कर्तुं शक्यते। इदानीम् एतावत्पर्यन्तं व्यक्तिः न शक्यार्थः इति मया नैव उच्यते।
व्यक्तिमात्रं शक्यार्थः न भवति, आकृतिमात्रं शक्यार्थः न भवति, जातिमात्रं शक्यार्थः न भवति। तर्हि शक्यार्थः कः इति चेत् व्यक्ति आकृति जातयस्तु पदार्थः इति सूत्रम्। एतत् सूत्रबलेन किम् उच्यते इत्युक्तौ अत्र प्रधान अङ्गभावः नियतः नास्ति। इत्युक्तौ व्यक्तिः विशेष्यं जातिः विशेषणम् इति प्रधान अङ्गभावः अत्र नियतः नास्ति। यदा तावत् अस्माकं भेदविवक्षा विशेष अवगतिः वर्तते, उदाहरणार्थं कृष्णा गौः, नीला गौः, श्वेता गौः, कपिला गौः इति विशेष अवगतिः अस्ति, भेदग्रहोऽपि वर्तते, भेदविवक्षापि अस्ति, तदा गोपदस्य व्यक्तिबोधकत्वं, जातिविशिष्टव्यक्तिबोधकत्वं। गोदर्शनं शुभम् इति प्रयोगः अस्ति। तत्र तावत् गोत्व जातिवाचकत्वं, यतः तत्र भेदविवक्षा न क्रियते। एतद् गोः दर्शनं शुभं, तद्गोः दर्शनं शुभम् इति भेदविवक्षा नास्ति, सामान्य अवगतिः एव अत्र उच्यते। तादृशस्थले जातिप्राधान्यबोधकत्वम् अस्ति गोपदस्य, लक्षणां विना। तदेव प्रधान अङ्गभावः नियतः नास्ति। घटो विवक्षा विशेषणं भवतु, चिन्ता नास्ति। न लक्षणा नापेक्षते, यतः घटत्वं गोपदशक्यार्थः। यदि घटत्वं नित्यम् इत्यभिप्रायेण प्रयुक्तम् इदं वाक्यं तर्हि प्रमाणम्। एतत् वयं यत्किमपि वा उच्यताम्, एतत् सूत्रबलेन कः निर्णयः जातः? त्रयाणामपि वाच्यत्वम् अस्ति, पदवाच्यत्वम् अस्ति, परस्परम् अङ्गाङ्गिभावः, प्रधानाङ्गभावः नियतः नास्ति। विवक्षा अस्ति चेत् कदाचित् जातिविशेषकबोधजनकत्वं, कदाचित् व्यक्तिविशेषक उच्यते। एकम् उदाहरणं प्रदर्शितं, पिष्टकमयी गौः इति एकम् उदाहरणं प्रदर्शितम् इति तत्र आकृतिप्राधान्यबोधजनकत्वम् अस्ति इति उच्यते। एतावता जात्याकृतिव्यक्तयस्तु पदार्थः इति। इदानीं व्यक्तिलक्षणम् उच्यते। तत्र व्यक्तिः गुणविशेषाश्रयमूर्तिः। व्यक्तिः व्यक्तिः सम्बन्धो नास्ति भोः। व्यक्तिः गुणविशेषाश्रयो मूर्तिः। व्यक्तिः नाम किम् इत्युच्यते इत्युक्तौ गुणाश्रयः विशेषाश्रयः मूर्तिः व्यक्तिः। गुणाश्रयः नाम रूपरसगन्धस्पर्शान्ताः गुरुत्वद्रवत्वस्नेह संस्काराश्रयाः एतादृशपदार्थाः मूर्तपदार्थाः व्यक्तिः इति उच्यते। अनन्तरं विशेषाश्रयः परिच्छिन्नपरिमाण आश्रयः, अव्यापिनः परिमाणस्य आश्रयः इति भाष्यम्। अनन्तरं मूर्तिः मूर्छित अवयवकत्वं, मूर्तित्वं नाम उपचित अवयवकत्वं। पृथिव्यप्तेजो वायवः, पृथ्वी यद्वर्धते, यद्द्रव्यं वर्धते, यस्य द्रव्यस्य उपचय अपचय भावः अस्ति स एव मूर्तिः इति शब्देन उच्यते। व्यक्ति अस्माभिः यथा उच्यते जात्याश्रयः सर्वोऽपि व्यक्तता नास्ति। व्यक्तिः गुणविशेषाश्रयो मूर्तिः इति जातम्। पारिभाषिकं मूर्तित्वं स्वीक्रियतां। कुत्र जात्याश्रयत्वेन व्यक्तित्वम् अस्ति। न भवति, न सत्ता जात्याश्रयः अस्ति खलु। इदानीम् अत्र भाष्ये मूर्तिशब्देन उपचय अपचय उपचयभावः यस्य वर्तते स एव मूर्तिपदार्थः, सा एव व्यक्तिः इति अत्र उच्यते भाष्ये। भवतां जात्याश्रयत्वेन व्यक्तिः गगनं वक्तव्यं चेत् तर्हि तादृशं वक्तुं शक्यते।
अनन्तरम् आकृतिः जातिलिङ्गाक्ष आकृतिः जातिलिङ्गाक्ष इत्युक्तौ जातिज्ञानज्ञापकत्वम् आकृतेः भवति। अतः यदा नियत अवयवानां समूहः अस्माभिः शास्त्रादीनां समूहः दृश्यते तर्हि गोत्रजातिः ज्ञाप्यते तत्र। तर्हि जातिः आकृतिः जातिलिङ्गाख्या। अतएव शास्त्रादिभक्तिः वक्तव्यम् उच्यते। शास्त्रादिभक्तिः सामान्यवचने एकं लिङ्गस्य भावः अस्ति। अतः शास्त्रादिभक्तिः आद्येषामेव अनन्तरं जातिर्नामका इत्युक्ते जातिः समानप्रसवात्मिका इत्युक्तौ भवता आदौ उक्तं खलु अनुगतबुद्धिजनिका जातिः। यदि सामान्यं न दृश्यते तर्हि सर्वत्रापि भिन्नेषु अधिकरणेषु अयं गौः अयं गौः अयं गौः इति समानाकारबुद्धिः नैव भवति। तर्हि जातिः भिन्नेषु अधिकरणेषु समानां बुद्धिं प्रसूते इति कृत्वा समानप्रसवात्मिका जातिः इति व्यक्ति आकृतिजातयस्तु पदार्थः इति सूत्रेण उपसंहारः क्रियते। नमस्कारः।